श्री गुरुभ्यो नमः। ओम तत्सत्। ओम गणानां त्वा गणपतिगं हवामहे कविं कविनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनः श्रृण्वन्नुतिभिः सीदसादनम् श्रीमहागणपतये नमः। एकदन्तं महाकायं लंबोदरं गजाननं विघ्नविनाशकं देवं हिरम्भं प्रणमम्यहम्। ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देव महेश्वरः गुरुरेव परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते सृष्टिस्थितिविनाशानं शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमोस्तुते शरणागत दीनार्त परित्राणपरायणे सर्वस्यार्ति हरे देवि नारायणि नमोस्तुते जयंती मंगला काली भद्रकाली कपालिनी दुर्गा शिवा क्षमा धात्री स्वाहा स्वधा नमोस्तुते महिषग्नि महामाये चामुंडे मुंडमालिनी आयुरारोग्य विजयं देहि देवि नमोस्तुते काली काली महाकाली कालिके पापहारिणी धर्म काम प्रदे देवी नारायणि नमोस्तुते। अथ शक्ति महात्म्य वर्णनं। ॐ नारद उवाच श्रुतं सर्वमुपाख्यानं प्रकृतिनं यथा ततं यच्छ्रुत्वा मुच्यते जन्तुर्जन्म संसारबन्धनात् अधुना श्रोतुमिच्छामि रहस्यं वेदगोपितं राधायाश्चैव दुर्गाया विधानं श्रुतिचोदितम् मोहिमा वर्णितोतीव भवता परयोर्दयः श्रुत्वा तं तद्गतं चेत् न कस्य स्यान्मुनीश्वर ययोरंशो जगत्सर्वं यन्नियम्यं चराचरं ययोर्भक्त्या भवेन्मुक्तिस्तद्विधानं बुधाधुना ययोरंशो जगत् सर्वं यन्नियम्यंश्चराचरं ययोर्भक्त्या भवेन्मुक्तिस्तद्विधानं वदाधुना महिमा वर्णितोतीव भवता परयोर्द्वयोः श्रुत्वा तं तद्गतं चेतो न कस्यास्यन्मुनीश्वर ययोरंशो जगत्सर्वं यन्नियम्यंश्चराचरं ययोर्भक्त्या भवेन्मुक्ति तद्विधानं वदाधुना नारायण उवाच श्रृणु नारद वक्ष्यामि रहस्यं श्रुतिचोदितं यन्न कस्यापि चख्यातं सारत्सारं परत्परं श्रुत्वा परस्मैनो वच्यं यतोऽतीव रहस्यकं मूलप्रकृतिरूपिण्यः संविदो जगदुद्भवे प्रादुर्भूतं शक्तियुग्मं प्राणबुद्ध्यधिदैवतं जीवानं चैव सर्वेषां नियन्त्री प्रेरकं सदा तदधीनं जगत्सर्वं विरारादिचराचरं यावत् यः प्रसादो न भावन्मोक्ष हि दुर्लभः ततस्तयः प्रसादार्थं नित्यं सेवेत तद्वयं तत्रादौ राधिका मन्त्रं श्रृणु नारद भक्तितः ब्रह्मविष्णादिभिर्नित्यं
नित्यं सेवितो यः परात्परः श्रीराधेति चतुर्थन्त्यं बह्निर्जायततः परं षडक्षरो महामन्त्रो धर्माद्यर्थप्रकाशकः मायावीजादिकश्चायं वाञ्छाचिन्तामणिः स्मृतः वक्त्रकोटिसहस्रैस्तु जिह्वाकोटिशतैरपि एतन्मन्त्रस्य माहात्म्यं वर्णितुं नैव शक्यते जग्राह प्रथमे मन्त्रं श्रीकृष्णो भक्तितत्परः उपदेशान्मूलदेव्या गोलोके रसमण्डले विष्णोस्तेनोपदिष्टस्तु तेन ब्रह्म विरक्तथा तेन धर्मस्तेन चाहमित्येषा हि परम्परा अहं जपामि तं मन्त्रं तेनाह मृषिरीरितः ब्रह्माद्या सकला देवा नित्यं ध्यायन्ति तं मुदा कृष्णार्चायं नाधिकारो यतो राधार्चनं विना वैष्णवैः सकलैस्तस्मत्कर्तव्यं राधिकार्चनं कृष्णप्राणाधिदेवी सा तदधीनविभुर्यतः राशेश्वरी तस्य नित्यं तया हीनन तिष्ठति राज्ञोति सकलं कामं समत्राधिति कीर्तिता अत्रोक्ताणं मनूनं च ऋषिरस्म्यहमेव च छन्दश्च देवि गायत्री देवतत्र च राधिका तारो वीजं शक्ति वीजं शक्तिस्तु परिकीर्तिता मूलवृत्त त्या षडङ्गानि कर्तव्यानि तरत्र च अथ ध्यायन् महादेवीं राधिकां रसनायिकां पूर्वोक्तरीत्या तु मुने सामवेदे विगीयते पूर्वोक्तरीत्या तु मुने सामवेदे विगीतया श्वेतचम्पकवर्णाभं शरदिन्दुसमाननां कोटिचन्द्रप्रतीकाशं शरदम्भजलोचनां बिम्बाधरं पृथुश्रोणिं काञ्चियूतनितम्बिनीं कुन्दपङ्क्तिसमानाभदन्तपङ्क्तिविराजितां क्षौमाम्बरपरिधानं बह्निशुद्धांशुकान्वितां ईषधस्य प्रसन्नस्यं करीकुम्भयुगस्तनीं सदा द्वादशवर्षीयां रत्नभूषणभूषितां शृङ्गारसिन्धुलहरिं भक्तानुग्रहकातरां मल्लिकामालतीकमालकेशपाशविराजितां सुकुमारङ्गलतिकां रासमण्डलमध्यगां वराभयकरं शान्तं शश्वत्सुस्थिरयौवनां सुकुमारङ्गलतिकां रासमण्डलमध्यगां वराभयकरं शान्तं शश्वत्सुस्थिरयौवनान् रत्नसिंहासनासीनां गोपीमण्डलनायिकां कृष्णप्राणाधिकां वेदबोधितां परमेश्वरीम् एवं ध्यात्वा ततो बाह्यशालग्रामे घटे थवा यन्त्रे वाष्टदले देवीं पूजयित् विधानतः आबाह्य देवीं तत्पश्चादासनादिप्रदीयतां मूलमन्त्रं समुच्चार्यश्चासनादिनिकल्पयेत् पाद्यन्तु पादयोर्दद्यान्मस्तकेऽर्घ्यं समीरितं मुखे त्वाच मनीयं स्यत्त्रिवारं मूलविद्यया मधुपर्कं ततो दद्यादिकाङ्गं च पयस्विनीं ततो नायत्स्नानशालं ताञ्च तत्रैव भावयेत् अभ्यङ्गादिस्नानविधिं कल्पयित्वाथवाससि ततश्च चन्दनं दद्यन्नानालङ्कारपूर्वकं पुष्पमाला बहुविधा तुलसीमञ्जरीयुतः पारिजातप्रसूर्णानि शतपत्रादिकानि च ततः कुर्यात् पवित्रं तत्परिवारार्चनं विभोः अग्निशासुरवायव्यमध्ये दिक्ष्वङ्गपूजनं कृत्वा पश्चादष्टदले दक्षिणवर्ततोग्रतः मालावतीमग्रदले बह्निकोणे च माधवीं रत्नमालं दक्षिणे च नैऋत्ये तु सुशीलकं पश्चादले शशिकलं पूजयेन्मतिमन्नरः मारुते पारिजातं चाप्युत्तरे च परावतिं ईशानकोणे सम्पूज्य सुन्दरी प्रियकारिणी ब्रह्मादयस्तु तद्बाह्ये
पालस्तु भूपुरे वज्रादीकान्युधायिनि देवीमित्थं प्रपूजयेत्। ब्रह्मादयस्तु तद्बह्ये पश्यापालस्तु भूपुरे वज्रादीकान्यायुधानि देवीमित्थं प्रपूजयेत्। ततो देवीं सावरणं गन्धद्यैरुपचारकैः राजोपचारसहितैः पूजयिन्मतिमन्नरः। ततस्तु वीतदेवेशीं स्तोत्रैर्नामसहस्रकैः सहस्रसङ्ख्यं च जपं नित्यं कुर्यात् प्रयत्नतः। य एवं पूजयेद्देवीं राधां राशेश्वरीं परां स भवेत् विष्णुतुल्यस्तु गोलोकं यतिसन्ततं। यः कार्तिक्यं पौर्णमास्यं राधाजन्मोत्सवं बुधः कुरुते तस्य सान्निध्यं दद्याद्राशेश्वरी परा। केनचित् कारणेनैव राधावृन्दवने वने वृषभानुसुता जाता गोलकस्थायिनी सदा। अत्रोक्तानां तु मन्त्राणां वर्णसङ्ख्याविधानतः पुरश्चरणकर्मोक्तं दशांशं होममाचरेत्। तिलैस्त्रीस्वादुसंयुक्तैर्जाहुवाद्भक्तिभावतः नारद उवाच। स्तोत्रं वद मुने सम्यक् येन देवी प्रसीदति। नारायण उवाच। नमस्ते परमेशानि रासमण्डलवासिनि राशेश्वरि नमस्तेस्तु कृष्णप्राणाधिकप्रिये। नमस्त्रैलक्यजननि प्रसीद करुणर्णव ब्रह्मविष्णुवादिभिर्देवैर्वन्द्यमानपदम्बुजे। नमः सरस्वती रूपे नमः सावित्री शंकरी गंगा पद्मावती रूपे षष्ठी मंगलचंडिके। मनसे तुलसी रूपे नमो लक्ष्मीस्वरूपिणी। नमो दुर्गे भगवती नमस्ते सर्वरूपिणी। मूल प्रकृति रूपं त्वं भजामः करुणार्णवं। संसार सागरादस्मानुद्धरं वदयं कुरु। इदं स्तोत्रं त्रिसंध्यं यः पठेत् राधां स्मरेन्नरः। न तस्य दुर्लभं किञ्चित् कदाचित् च भविष्यति। देहान्ते च वसे नित्यं गोलोके रसमण्डले। इदं रहस्यं परमं न चाख्येयन्तु कस्यचित्। अधुना श्रीनु विप्रेन्द्र दुर्गादेव्यविधानकं यस्यः स्मरणमात्रेण पलायन्ते महापदः। एनां न भजते यो हि तादृं नास्त्येव कुत्रचित्। सर्वपास्या सर्वमाता शैवी शक्तिर्महद्भुता सर्वबुद्ध्यधिदेवीयमन्तर्यामी स्वरूपिणि। दुर्गसङ्कटहन्त्रीति दुर्गेति प्रथिता भुवि। वैष्णवानां च शैवानामुपास्येयं च नित्यशः। मूलप्रकृतिरूपा सा सृष्टिस्थित्यन्तकारिणि। तस्या नवक्षरं मन्त्रं वक्षे मन्त्रोत्तमोत्तमं। वाग्भवं शम्भुवनिता कामबीजं ततः परं। चामुण्डा वै पदं पश्चद्विच्चे इत्यक्षरद्वयं। नवक्षरो मनुः प्रोक्तो भज तं कल्पपादपः। ब्रह्मविष्णुमहेशानरीषयस्य प्रकीर्तितः। छन्दंस्युक्तानि सततं गायत्रीष्णी नुष्टुभः। ब्रह्मविष्णुमहेशानरीषयस्य प्रकीर्तितः। छन्दंस्युक्तानि सततं गायत्रीयुष्णिग्नुष्टुभिः। महाकाली महालक्ष्मी सरस्वती देवता स्यद्रक्तदन्तिका बीजं दुर्गा च भ्रमरी तथा। नन्दशाकम्भरी देव्यौ भीमा च शक्तयः स्मृतः। धर्मार्थकाममोक्षेषु विनियोग उदारहृतः। ऋषिच्छन्दो दैवतानि मूलौ वक्ते हृदि नसेत्। स्तनयः शक्तिबीजानि न्यसेत् सर्वार्थसिद्धये। बीजत्रयैश्चतुर्भिश्च द्वाभ्यां सर्वेण चैव हि। बीजत्रयैश्चतुर्भिश्च द्वाभ्यां सर्वेण चैव हि। षडङ्गानि मनः कुर्याज्जातियुक्त निदेशिकः। शिखायां लोचनद्वन्द्वश्रुतिनाशननेषु च
गुदेनस्यन्मन्त्रवर्णन् सर्वेन्व्यापकं चरेत् खड्गचक्रगदावानचापनीपरिघं तथा शूलं भुषुण्डिं च शिरः शङ्खं सन्दधतिङ्करै महाकालीं त्रिनयनं नानभूषणभूषितं नीलाञ्जनसमप्रख्यं दशपादननं भजे मधुकैटवनाशर्थं यं तुष्टाबम्बुजासनः एवं ध्यायन्महाकालीं कामबीजस्वरूपिणीं अक्षमालं च परशुं गदेशूकुलिशानि च पद्मं दण्डुष्कुण्डिकं च दण्डं शक्तिमसिं तथा चर्माम्बूजं तथा घण्टं सुरापत्रं च शूलकं पाशं सुदर्शनं चैव दधतीमरुणप्रभां रक्ताम्बुजासनगतं मायाबीजस्वरूपिणीं महालक्ष्मीं भजे देवं महिषासुरमर्दिनीं घण्टाशूलेहलं शङ्खं मूषलं च सुदर्शनं धनुर्वानन् हस्तपद्मैर्दधानं कुन्दसन्निभां शुम्भादिदैत्यसंहर्तृं वाणीबीजस्वरूपिणीं महासरस्वतीं ध्यायेत् सच्चिदानन्दविग्रहाम् यन्त्रमस्याश्विनु प्राज्ञत्रस्रं षट्कोणसंयुतं ततोष्टदलपद्मं च चतुर्विंशतिपत्रकं भूगृहेण समायुक्तं यन्त्रमेवं विचिन्तयेत् शालग्रामे घटे वापि यन्त्रे वा प्रतिमासु वा वानलिङ्गे वा सूर्ये यजेद्देवीमनन्यधीः जयादिशक्तिसंयुक्ते पीठदेवीं प्रपूजयेत् पूर्वकोणे सरस्वत्या सहितं पद्मजं यजेत् श्रिया सह हरिं तत्र नैऋते कोणके यजेत् पार्वत्या सहितं शम्भुं वायुकोणे समर्चये देव्या उत्तरतः पूज्यः सिंहो वामे महाशुरम् महिषं पूजयेद्दन्ते षट्कोणेषु यजेत्क्रमात् महिषं पूजयेदन्ते षट्कोणेषु यजेत्क्रमात् नन्दजं रक्तदन्तं च तथा शाकम्भरीं शिवां दुर्गां भीमं भ्रामरीं च ततो वसुदलेषु च ब्रह्मीं माहेश्वरीं चैव कौमरीं वैष्णवीं तथा वाराहीं नारसिंहीं च ऐन्द्रीं चामुण्डिकां तथा पूजयेच्च ततः पश्चात्तत्पत्रेषु पूर्वतः विष्णुमायां चेतनं च बुद्धिं नित्रं सुधां तथा छायां शक्तिं परं तृष्णं शान्तिं जातिं च लज्जया शान्तिं श्रद्धां कीर्तिलक्ष्म्यौ धृतिं वृत्तिं श्रुतिं स्मृतिं दयां तुष्टिं ततः पुष्टिं मातृभ्रान्ति इति क्रमात् ततो भूपुरकोणेषु गणेशं क्षेत्रपालकं वटुकं योगिनिश्चापि पूजयेन्मतिमन्नरः इन्द्राद्यानपि तद्बह्ये वज्राद्यायुधसंयुतान् पूजयेदनयारित्या देवीं सावरणं ततः राजोपचारान् विविधान् दद्यादम्बा प्रतुष्टये ततो जपेन्नवार्णं च मन्त्रं मन्त्रार्थपूर्वकं ततः सप्तशतिस्तोत्रं देव्या अग्रतु सम्पठेत् ननेन सदृशं स्तोत्रं विद्यते भुवनत्रये ततश्चानेन देवेशीं तोषयेत् प्रत्यहं नरः धर्मार्थकाममोक्षानामालयं जयते नरः इति ते कथितं विप्र श्रीदुर्गाया विधानकं कृतार्थता येन भवेत् तदेतत्कथितं तव सर्वे देवा हरिब्रह्म प्रमुखा मनवस्तथा मुनयो ज्ञाननिष्ठाश्च योगिनश्चाश्रमस्तथा लक्ष्यादयस्तथा देव्यः सर्वे ध्यायन्ति तां शिवां तदैव जन्मसाफल्यं दुर्गास्मरणमस्ति चेत् चतुर्दशापि मनवो ध्यात्वा चरणपङ्कजं मनुत्वं प्राप्तवन्तश्च देवः स्वं स्वं पदं तथा तदेतत्सर्वमाख्यातं रहस्यातिरहस्यकं प्रकृतीनां पञ्चकस्य तदंशानं च वर्णनं
श्रुत्वै तन्मानुजो नित्यं पुरुषार्थचतुष्टयं लभते नात्र संदेह सत्यं सत्यं मयोदितं अपुत्रो लभते पुत्रं विद्यार्थी प्राप्नुयच्च तं यं यं कामं स्मरेद्वापि तं तं श्रुत्वा समाप्नुयात् नवरात्रे पठेदेतद्देव्यग्रे तु समाहितः परितुष्टा जगद्धात्री भवत्येव हि निश्चितं नित्यमेकैकमध्यायं पठेद्यः प्रत्यहं नरः तस्य वश्या भवेद्देवी देवी प्रियकरो हि सः शकुनांश्च परीक्षेत नित्यमस्मिन् यथाविधि कुमारी दिव्यहस्तेन यद्वा वटुकरम्बुजत् मनोरथं तु संकल्प्य पुस्तं पूजयत्ततः देवीं च जगदीशानिं प्रणमेच्च पुनः पुनः सुस्नातं कन्यकां तत्रानीयाभ्यर्च यथाविधि सुस्नातं कन्यकां तत्रानीयाभ्यर्च यथाविधि शलाकां रोपयन्मध्ये तया स्वर्णेन निर्मितं शुभं वाप्य शुभं यत्र यदा याति च तद्भवेत् शुभं वाप्य शुभं तत्र यदा याति च तद्भवेत् उदासीनेऽप्युदासीनं कार्यं भवति निश्चितम् इति श्रीदेवी भागवते महापुराणे अष्टादशसाहस्र्यां संहितायां वैयासिक्यां नवमस्कन्धे नारद नारायण संवादे शक्ति महात्म्य वर्णनं नाम पञ्चाशोऽध्यायः ओम तत्सत् ओम यदक्षरं परिभ्रष्टं मात्रहीनं च यद्भवेत् पूर्णं भवतु तत्सर्वं तत्प्रसादात्महेश्वरी ओम।